इंद्रकृत लक्ष्मी स्तोत्रम् ओम नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मस्थायै नमो नमः पद्मासनाय पद्मिन्यै वैष्णवै च नमो नमः सर्वसंपत्स्वरूपाय सर्वदात्रे नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्ति प्रदात्रे च हर्षदात्रे नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदैवे महादेवे नमो नमः शन्यधिष्ठा दैवे च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठेया महालक्ष्मीर्लक्ष्मीशिरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिसागवां माता दक्षिणायज्ञकामनि अदितिर्देव माता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वदा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायण परायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्य प्रदापरा यया विना जगत्सर्वे भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबन्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा त्वया हि नो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनन्दानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनन्दस्तु स चेज्जीवति चैवतः त्वया हि नो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तञ्च विषयं देहि मह्यं सनातनी वयं वावत्त्वया हीना बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिदेहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्ता च महेन्द्रश्च सर्वैसुरगणैः सह प्रणमामशाश्रुनेत्रो मूर्ध्ना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुपरिहारं सुरारार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालं मनोहरं केशवाय ददा लक्ष्मी सन्तुष्टा सुरसंसदि ययुदेवाश्च सन्तुष्टा स्वं स्वं स्थानं च नारद देवी ययो ऐ हरे क्रोडं दुष्टा क्षिरोदशायिनः ययुतुश्चैव स्वगृहं ब्रह्मेशानि च नारद दत्त्वा शुभाशिषं तौ च देवेभ्य प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यस भवेत् राजराजेश्वरो महान्